శ్రీ బాలా మానస పూజా స్తోత్రం. ఉద్భానుసహస్రకాంతిమరుణ చౌమాంబరాళాంకృతాం గంధాలిప్తపయోదరాం జపవటీం విద్యామభీతిం వరం హస్తాం జైర్దతీం త్రినేత్ర విలసద్వక్త్రారవిందశ్రియం దేవీం బద్ధహిమాంశురత్ మకుటాం వందే రవిందస్థితాం येन दरास्म कृतोन्नतधिष्ण्यं हेमविनिर्मितपादमनोज्ञं शोणशिलाफलकं च विशालं देवी सुखासनमद्य ददामि ईशमनोहररूपविलासे शीतलचन्दनकुङ्कुममिश्रं ह्यद्य परिपूर्णं पाद्यमिदं त्रिपुरेशि गृहाण लब्धभवत्कर्णोऽहमिदानीं रक्तसुमाक्षतयुक्तमनर्घं रुक्मविनिर्मितपात्रविशेषे प्यर्दमिदं त्रिपुरेशि गृहाण हीमिति मन्त्रजपेन सुगम्ये हेमलतोज्ज्वलदिव्यशरीरे योगी मनः समशीतजलेन ह्याचमनं त्रिपुरेद्य विदेहि हस्तलसत्कटकादिसुभूषाः आदरतोऽम्बवरोऽप्यनिधाय चन्दनवासितमन्त्रततोयै स्नानमयि त्रिपुरेशि विदेहि सच्चितमम्बमया ह्यतिमूल्यं कुङ्कुमशोणमतीव मृदुत्वं शङ्करतुङ्गतरङ्गनिवासे वस्त्रयुगं त्रिपुरे परिदेहि कन्दलदंशुकिरीटमनर्घं कुङ्कणकुण्डलनूपुरहारम् अंगदमङ्गुलिभूषणमम्ब स्वीकुरु देवि पुरादिनि वासे हस्तलसद्वरभीतिहमुद्रे शस्ततरं मृगनाभिसमेतं सुकुङ्कुममिश्रं चन्दनपङ्कमिदं च गृहाण लब्धविकासकदम्बकजाति चम्पकपङ्कजकेतकयुक्तैः पुष्पचयैर्मनसामुचितैस्त्वाम् अम्बपुरेशि भवानि भजामि हि पदशोभिमहामनुरूपे दूरसि मन्त्रवरेण मनोज्ञम् अष्टसुगन्धरजकृतमाद्ये धूपमिमं त्रिपुरेशि ददामि सन्तमसापहमुज्ज्वलपात्रे गव्यधृते परिवर्तितदेहं चम्पककुङ्कुमवृन्दसमानं दीपगणं त्रिपुरेद्य गृहाण कल्पितमद्य धियामृतकल्पं दुग्धसितायुतमन्नविशेषं माशविनिर्मितपूपसहस्रं स्वीकुरु देवि निवेदनमाद्ये लङ्कितकेतकवर्णविशेषैः शोधितकोमलनागदलैश्च मौक्तिकचूर्णयुतै क्रमुकाद्यैः पूर्णतराम्बपुरस्तव पात्रे ह्रीतयपूरितमन्त्रविशेषं पञ्चदशीमपि षोडशरूपं सञ्चितपापहरं च जपित्वा मन्त्रसुमज्जलिमम्ब ददामि श्रीपदपूर्णमहामनुरूपे श्रीशिवकाममहेश्वर ह्यद्ये श्रीगृहवन्दितपादपयोजे बालवपुर्धरदेवि नमस्ते इति श्रीबालामानसपूजास्तोत्रम्।